तृतीयस्कन्धः अथ पञ्चविंशोऽध्यायः 25th chapter from श्लोका 1. शौनक उवाच कपिलः तत्त्वसङ्ख्याता भगवान् आत्ममायया जातः स्वयमजः साक्षात् आत्मप्रत्यप्तये नृणाम् न हि अस्य वश्वनः पुंसाम् परिम्नः सर्वयोगिनाम् श्रुतौ श्रुतदेवस्य भूरि तृप्यन्ति मे सवः यद्यद्विदत्ते भगवान् स्वच्छन्दात्मात्ममायया तानि मे श्रद्धदानस्य कीर्तन्यानि अनुकीर्तय सूत उवाच वैपायनसकस्त्वेवम् मैत्रेयो भगवान् तथा राहेदं विदुरं प्रीत आन्वीक्षिक्यां प्रचोदितः मैत्रेय उवाच पितरिः प्रस्थितेरण्यम् मातुः प्रियचिकीर्षया तस्मिन् बिन्दुसरे वात्सीत् भगवान् कपिलः किल समासीनमकर्माणम्
तत्त्वमार्गाग्रदर्शनम् ससुतं देवहूत्याः भ्रातुः संस्मरति वचः देवहूतिरुवाच निर्विण्णानितरां भूमन् असद् इन्द्रियदर्शनात् येन सम्भाव्यमानेन प्रपन्नान्धं तमः प्रभो असद् इन्द्रिय दर्शनात् तस्य त्वं तमसोऽन्धस्य दुष्कारस्वाध्यवारगम् तच्चक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात् य आद्यो भगवान् पुंसाम् ईश्वरो वै भवान् किल लोकस्य तमसान्धस्य चक्षुः सूर्य इवोदितः अथ मे देव सम्मोहम् अपाकृष्टुं त्वमर्हसि यो अवग्रहोऽहं ममेतीति यो अवग्रहोऽहम् अमेतीति एतस्मिन् योजितः त्वया तन्त्वागताहं शरणं शरण्यम् स्वभृत्य संसारतरोकुतारम् जिज्ञासयाहं प्रकृते पुरुषस्य
तद्धर्मविदां वरिष्ठम् मैत्रेय उवाच इति सम्मातुर्निरवध्यवीप्सितम् निशम्य पुंसाम् अपवर्गवर्धनम् धियाभिनन्द्यात्मवतां सतां गतिः बभाष ईशस्मितशोभिताननः भगवानुवाच योग आध्यात्मिकः पुंसाम् मतो निःश्रेयसाय मे अत्यन्तोपरतिर्यत्र दुःखस्य च सुखस्य च तमिदं ते प्रवक्ष्यामि यमवोचं पुराणघे ऋषीणां श्रोतुकामानाम् योगं सर्वाङ्गनैपुणम् चेतः खल्वस्य बन्धाय मुक्तये च आत्मनो मतम् गुणेषु सक्तं बन्धाय रतं वा पुंसि मुक्तये अहं ममाभिमानैः कामलोभादिभिर्मलैः नीतं यदा मनः शुद्धम् अदुःखम् असुखं समम्
तदा पुरुष आत्मानं केवलं प्रकृतेः परम् निरन्तरं स्वयं ज्योतिः अनिमानम् अखण्डितम् ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन च आत्मना परिपश्यत् उदासीनम् प्रकृतिं च हतौजसम् न युज्यमानया भक्त्या भगवती अखिलात्मनि सदृशोऽस्ति शिवः पन्था योगिनां बद्धसिद्धये योगिनां ब्रह्मसिद्धये न युज्यमानया भक्त्या प्रसंगमजरं पाशम् आत्मनः कवयो विदुः स एव साधुषु कृतः मोक्षद्वारम् अपावृतम् तितिक्षवः कारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवः शान्ताः साधवः साधुभूषणाः मयि अनन्येन भावेन भक्तिं कुर्वन्ति ये दृढाम् मत्कृते त्यक्तकर्माणः त्यक्तस्वजनबान्धवाः मदाश्रया कथामृष्टाः
शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापा नैतान्मद्गतचेतसः प्रयेते साधवः साध्वीः सर्वसङ्गविवर्जिताः सङ्गस्तेष्वतते प्रार्थ्यः सङ्गदोषहराहिते तथा प्रसङ्गान् मम वीर्यसंविदः भवन्ति हृत्कर्णरसायना कथाः तज्जोषनादाश्वपवर्गवर्त्मनि श्रद्धारितिर्भक्त्यनुक्रमिष्यति श्रद्धारतिर्भक्त्यनुक्रमिष्यति श्री हरये नमः। ராதே கிருஷ்ணா. ராதே கிருஷ்ணாமா. நீங்களும் இருந்தேனா? இருக்கேன். ஆனா இவ சொல்றது கேக்குறது நல்லா இருக்கு. நான் சொல்றதை விட இவாள சொல்ல